दोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतां गावो दास्योऽश्वान् विन्देयं पुरुषानः। यः शुचिः प्रयतो भूत्वा जुहुयादाज्यमन्वः सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे।